नमस्काराः सुहृदः। यस्तने पंचपञ्चाशत्तमे पाठे उपसर्गात् सुनोति इत्यादि सूत्रस्य व्याख्या प्रसंगे सेनय धातु पर्यन्तं व्याख्यानं संजातम् आसीत्। तदग्रे अद्य व्याख्या प्रारभ्यते। सेनय इत्यग्रे वर्तते सेध। सेध इति षिद धातोः शप प्रत्यय विशिष्टस्य ग्रहणम् अस्ति। शप विकरण विशिष्टः षिद धातुः अस्ति सूत्रे निर्दिष्टः। षिद धातुः त्रिषु स्थानेषु वर्तते। अत्रैव षिदगत्याम् इत्यस्य प्रकरणम् अस्ति। तस्यैव धातोः षत्वं विधातुम् उपसर्गात् सुनोति इत्यादि सूत्रम् उपस्थापितम् अस्ति। एतस्मादनन्तरं षिधु शास्त्रे मांगल्ये च इति धातुः आगमिष्यति। सः उदित वर्तते। अयम् उदित नास्ति। षिधगत्याम् अत्र अकारः इत्संज्ञकः अस्ति। तत्र आगामिनी धातौ ऊकारः इत्संज्ञकः वर्तते। उदित अस्ति इड् विकल्पार्थम्। तो द्वौ धातु अत्रैव स्तः। षिधगत्याम् इति एकः, षिधु शास्त्रे मांगल्ये च इति द्वितीयः। तृतीयः षिधु संग्राद्धौ इति धातुः दिवादौ वर्तते। शन विकरण तस्य रूपं भवति सिद्ध्यति। सिद्ध्यति प्रसिद्ध्यति इति प्रसिद्धमेव पदं विद्यते। सर्वे प्रयुञ्जते। अनेन प्रकारेण इदं कार्यं सिद्ध्यति। त्रिषु सिद्ध धातुषु अत्र कस्य ग्रहणं वर्तते? भौवादिकयोः द्वयोः सिद्ध धातुओः ग्रहणं वर्तते, न तु दैवादिकस्य। दैवादिकस्य व्यावृत्त्यर्थम् एव शप विकरण विशिष्टः सेध इति निर्देशः कृतः वर्तते। सेध इति शप विकरण विशिष्ट निर्देशेन शन विकरणस्य षिधु संग्राद्धौ इति दैवादिकस्य धातोः व्यावृत्तिः संजाता। अतः दैवादिकस्य तस्य धातोः सकारस्य षत्वं न भविष्यति। परिसिद्ध्यति, प्रतिसिद्ध्यति, अनुसिद्ध्यति, अतिसिद्ध्यति, अधिसिद्ध्यति। तत्र सकारः एव स्थास्यति। किन्तु बहुवादिकयोः द्वयोः धातुओः अनयोः द्वयोः धातुओः वलाद्यार्धातुकं विहाय अन्येषु प्रत्ययेषु रूपाणि समानानि एव भवन्ति। सेधति सेधति, शिषेध शिषेध, द्वयोरपि रूपम्। सेधिता सेधिता, सेधिष्यति सेधिष्यति, समानानि रूपाणि सन्ति। यत्र यत्र बलादि आर्धातुकं भवति तत्र तत्र तस्य इति विकल्पो भविष्यति उदित्वात्। स्वरति सूति सूयति धूयोदितो वा इति सूत्रं वक्ष्यति। तेन सूत्रेण उदितः धातोः परस्य बलादेः आर्धधातुकस्य इडागमो विकल्पेन भवति। तत्र विशेषः। अनयोः धातुओः सकारस्य उपसर्गस्थात् निमित्तात् इणः परत्वे सति षत्वं भवति। यथा सेधति इत्यत्र नि इति उपसर्गयोगे नि सेधति, अत्र नि इति उपसर्गः, तत्स्थं निमित्तम् इकारः इण्, तस्मात् परस्य सेधतेः सकारस्य
षत्वं भवति, रूपं भवति, निषेधति, प्रतिषेधति, परिषेधति, अनुषेधति, एवं प्रकारेण। प्रतिषेध निषेध शब्दौ तु व्याकरण शास्त्रे नितरां सुप्रसिद्धौ बाहुल्येन प्रयुक्तौ वर्तेते। यणः प्रतिषेधो वाच्यः, प्रतिषेधः तत्र प्रति इति उपसर्गात् परस्य सिद्ध धातोः सकारस्य षत्वं भवति। निषेधः अस्य विधेः अनेन अपवादेन निषेधो भवति। निषेधकानि सूत्राणि, निषेधकानि वचनानि भवन्ति। निषिध्यते, प्रतिषिध्यते, एतयोः शब्दयोः बाहुल्येन प्रयोगो भवति व्याकरण शास्त्रे। एतदर्थमेव इदं सूत्रम् अत्र उपस्थापितं वर्तते। अस्य उदाहरणं प्रदत्तम् अस्ति अग्रे। निषेधति, सिद्धधातोः सर्वाणि रूपाणि तु उक्तानि, सिद्धति इत्यादीनि। तत्र नि इति उपसर्गयोगे तस्मात् परस्य सिद्धतेः सकारस्य मूर्धन्यादेशे कृते निषेधति इति रूपम् एवं प्रतिषेधति। स्पष्टं जातं। षेध इति शब्दस्य किं शब्दकरण विशिष्टस्य ग्रहणस्य किं प्रयोजनम् इति स्पष्टमस्ति। दैवादिकस्य सिद्ध्यतेः षत्वं न भवति, बहुवादिकयोः द्वयोः सिद्ध धातोः शकारस्य षत्वं भवति। सेध इत्यग्रे वर्तते सिच। सिच अयं श प्रत्यय विशिष्टः प्रयोगः। तुदादौ शः विकरणो भवति। श विकरण विशिष्टस्य ग्रहणम् अस्ति सिच। श प्रत्यय परे उपधा गुणो न भवति। शस्य ङित्वात् सार्वधातुकमपित्, अपित् सार्वधातुकं ङिद्वद् भवति। शप्तु पित् वर्तते, अतः शप् ङिद्वत् नास्ति। शपं विहाय ये अन्ये विकरणाः सन्ति, श्यन्, श्नुः, स्ना, शः इत्येते सर्वे अपितः सन्ति। षित्वात् सार्वधातुक संज्ञा वर्तते, अतः षित्वात् सार्वधातुकम्, अपित्वाच्च ङिद्वद् भावः। तेन एतेषु विकरणेषु परेषु सार्वधातुकार्धातुकयोः इत्यनेन वा पुगन्त लघुपदस्य च इत्यनेन वा इगन्तस्य अङ्गस्य वा लघुपदस्य अङ्गस्य वा गुणो न भवति। अतः सि च इति निर्देशः वर्तते। शिच धातुः क्षरणे वर्तते। शिच क्षरणे तुदादौ पठितः अयं धातुः अस्ति। अयम् उभयपदी वर्तते। परस्मैपदे अपि प्रयुज्यते, आत्मनेपदे अपि प्रयुज्यते। परस्मैपदे रूपं भवति सिञ्चति, आत्मनेपदे सिञ्चते। सिञ्चति सिञ्चते धातोः नुमागमो भवति। शे मुचादीनाम् इति सूत्रेण मुचादीनां धातूनां शे प्रत्यये परतः नुमागमो भवति। नुम् मित् अस्ति, अतः मित्वात् मिदुचोन्त्यात् परः इत्यनेन अन्त्यात् अचः परो भवति। शिच् इत्यत्र अच वर्तते। इकारः स एव आदिः, स एव मध्यः, स एव अन्त्यः। तस्मात् अन्त्यात् अचः इकारात् परः नुम् भवति। सि न च इति रूपं जायते। नकारस्य अनुस्वारे परसवर्णे शिञ्च इति। लटि रूपद्वयं भवति, शिञ्चति शिञ्चते। तत्र इण घटित उपसर्ग योगे तस्मात् परस्य धातुः सकारस्य षत्वं भवति। यथा अभिषिञ्चति, अभिषिञ्चते, निषिञ्चति, निषिञ्चते, अधिषिञ्चति, अधिषिञ्चते, प्रतिषिञ्चति, प्रतिषिञ्चते। अभिपूर्वकस्य तु
प्रयोग बाहुल्यम वर्तते अभिषेकः रुद्राभिषेकं कुर्वन्ति भवन्तः तत्र अभिषेक शब्दः वर्तते अभि इति उपसर्गात् परस्य सिच धातोः सकारस्य षत्वम् अस्ति अभिषिच्य इति प्रयोगो भवति अभिषेकं कृत्वा इत्यस्मिन् अर्थे अभिषिक्तः पदाभिषिक्तः पदे अभिषिक्तः पदाभिषिक्तः पट्टाभिषेकः भवति अभिषेकः पट्टाभिषेकः अभिषिक्तः पदाभिषिक्तः एवं अभिपूर्वकस्य सिचः प्रयोग बाहुल्यं वर्तते तत्र सर्वत्र षत्वं दृश्यते अभिष्टोता स्तु धातु अभिषेक्ता अभिषेक्ष्यति अभिषेक्ष्यते एवं प्रयोगः भवन्ति सिचः ग्रहणं किमर्थम् इति स्पष्टं संजातं तौदादिकस्य शिक्षरणे इति धातोः सकारस्य उपसर्गस्थात् निमित्तात् परस्य षत्वं भवति अग्रे कः धातुः वर्तते संज संज धातुः अस्ति भुवादौ संज संज्ञे संगार्थकः संज धातुः वर्तते अयं परस्मैपदी वर्तते संज इत्यत्र उपधायां यः नकारः नकारस्य अनुस्वारे परसवर्णे कृते य इति रूपं जातमस्ति तस्य नकारस्य उपधाभूतस्य नकारस्य लूपो भवति दंश संज स्वंजां शपि इति सूत्रं वर्तते शपि विकरणे परे दंश धातोः संज धातोः स्वंज धातोश्च उपधाभूतस्य नस्य लोपो भवति अनुस्वार परसवर्णयोः असिद्धत्वात् उपधायां नकार एव दृश्यते सूत्र दृष्टौ नलुप विधायकं यत् सूत्रं तद् दृष्टौ नकार एव वर्तते कुतः अनुस्वार परसवर्णयोः असिद्धत्वात् नकारस्य लोपो भवति परस्मैपदी धातुरस्ति शप विकरणो भवति तर्हि रूपं किं भवति सजति परि इत्यादि उपसर्ग योगे धातोः सकारस्य उपसर्गात् सुनोति इति सूत्रेण षत्वे कृते परिषजति अभिषजति अनुषजति निषजति विषजति एवं प्रकारेण रूपाणि षत्व विशिष्टानि दृश्यन्ते श्रूयन्ते अग्रे स्वंज अयमपि बहुवादिकः एव धातुः वर्तते स्वंज परिष्वङ्गे परिष्वङ्गे इति यः अर्थनिर्देशः अस्ति तत्र परि इति उपसर्गात् परस्य धातोः सकारस्य मूर्धन्यादेशः अस्ति अनेन सूत्रेण स्वंज परिष्वङ्गे इति अर्थनिर्देशः अयमपि संज धातुवत् नकारोपधः वर्तते तस्य नकारस्य तेनैव सूत्रेण दंश संज स्वंजां शपि इत्यनेन नकारस्य लोपो भवति अयं धातु आत्मनेपदी वर्तते अतः अस्य रूपं भवति लटि स्वजाते तत्र एण घटित उपसर्ग योगे रूपाणि भवन्ति परिष्वजते अनुष्वजते सुष्वजते अतिष्वजते अधिष्वजते विष्वजते निष्वजते इत्यादि रूपेण लुटि स्वंक्ता लिटि स्वंक्ष्यते परिष्वंक्ता परिष्वंक्ष्यते अनुष्वंक्ता अनुष्वंक्ष्यते
इत्यादि रूपेण प्रयोगाः भवन्ति। तर्हि ये धातवः अत्र सूत्रे निर्दिष्टाः तेषां सर्वेषां परिचयः षत्वे कृते कीदृशानि रूपाणि भवन्ति इति रूपनिर्देशाः उक्ताः। अतः अग्रे सूत्रान्तरं पठनीयम्। एतस्मात् अग्रे सूत्रं वर्तते सदिर प्रतेः। अत्रापि सूत्रे पदद्वयं वर्तते। सदिः इति एकम्, अप्रतेः इति द्वितीयम्। अप्रतेः इत्यत्र तु पंचमी विभक्तिः वर्तते, पंचम्याः एकवचनम् अस्ति। सदिः इत्यत्र प्रथमा अस्ति, सा प्रथमा षष्ठ्यर्थे वर्तते। सदिः अर्थात् सदेः। अन्यत् सर्वं तथैव वर्तते। यथा उपसर्गात् शृणोति इत्यादि सूत्रस्य अर्थः कृतः, तथैव अस्यापि सूत्रस्य अर्थः करणीयः। अप्रतेः अर्थात् प्रतिभिन्नात् उपसर्गात्। उपसर्गात् इति अनुवृत्तं। प्रतिभिन्नात् उपसर्गात् परस्य सदेः सस्य मूर्धन्यो भवति। सस्य मूर्धन्यो नाम षकारः। प्रतेः उपसर्गात् परस्य न भवति। एतदर्थमेव इदं सूत्रं पृथक् कृतम्। अन्यथा उपसर्गात् शृणोति इत्यादि सूत्रे एव अस्यापि सदेः अपि प्रयोगः योगः कर्तव्यः आसीत्, किन्तु तत्र पाठे कृते यथा अन्येषां धातूनां षत्वं भवति सर्वेभ्यः इन घटितेभ्यः उपसर्गेभ्यः परेषां, तथैव अस्यापि स्यात्। प्रति इति उपसर्गात् परस्यापि षत्वं स्यात्, तत् नेष्टम्। अतः इदं पृथक् सूत्रितं। सदिर प्रतेः। सदेः सकारस्य षत्वं भवति, किन्तु प्रतेः परस्य न भवति। अतः षद्धातोः रूपं जानाति। लट्टि किं रूपं भवति? षद्धातोः षड्लृ विशरणगत्यवसाधनेषु धातुः वर्तते। अयं धातुः भ्वादौ अपि वर्तते, किञ्च तुदादौ अपि वर्तते। रूपाणि तु सर्वत्र समानानि एव भवन्ति। भ्वादौ अपि तुदादौ अपि उभयत्रापि पठितस्य धातोः सर्वेषु लकारेषु सर्वाणि रूपाणि समानानि एव भवन्ति। सद धातोः शिति प्रत्यये परे शपि परे अपि शे परे अपि सीदादेशो भवति। सदः स्थाने सीद आदेशो भवति। सार्वधातुकेषु चतुर्ष्वपि लकारेषु लटि लोटि लङि विधिलिङि। यत्र षित् प्रत्ययः अस्ति शप वा शः वा तत्र सदः स्थाने सीदादेशो भवति। सूत्रं स्मरन्ति? केन सूत्रेण सदः स्थाने सीदादेशो भवति? पा पाघ्रात् मा स्थाम न दाण दृश्यर्ति सर्ति शद सदाम पीब जिग्र धाम तिष्ठ मन यच्छ पश्यर्छ धौ श्रीय सीदाः। अंतिमः धातुः वर्तते सदाम इत्यत्र सद, सीदा इत्यत्र सीद आदेशः। स्थानेषु अन्त्यः सद, आदेशेषु अन्त्यः सीद। सदः स्थाने सीदादेशो भवति। सीदति इति रूपं भवति लटि। वादौ अपि तुदादौ अपि तत्रापि भवति सीदादेशः शप्रत्यये परे। भ्वादौ अपि भवति शपि प्रत्यये परे। अतः रूपं समानम् एव भवति। सीदति सीदतः, सीदन्ति सीदसि सीदतः सीदतः, सीदामि सीदावः सीदामः। आर्धातुकेषु षट्स्वपि लकारेषु द्वयोः अपि गणयोः सर्वाणि रूपाणि समानानि एव भवन्ति। तर्हि प्रश्नः कोऽपि जायते मनसि?
यदि सर्वेषु लकारेषु सर्वाणि रूपाणि समानानि एव भवन्ति तर्हि किमर्थं द्वयोः स्थानयोः द्वयोः गणयोः अस्य धातोः पाठः कृतः? एकत्रैव पठनीया। रूपाणि तु सर्वाणि समानानि एव सन्ति। तर्हि द्वादौ वा तुदादौ वा एकत्र पाठः क्रियताम्। उभयत्र पाठः किमर्थं क्रियते? अस्ति प्रश्नः। प्रश्नस्य उत्तरं जानन्ति? नहीं। आच्छी नद्योर्नुम् इति सूत्रं स्मर्यते? किं भवति अनेन सूत्रेण? नुमागमो भवति। शी नद्योः परयोः शी आदेशे शी इति आदेशः केन सूत्रेण भवति? शी इति आदेशः शी ईकारान्तः शी इति आदेशः भवति। औ औट् अनयोः प्रत्यययोः स्थाने शी इति आदेशो भवति। केन सूत्रेण? तेन तु सर्वनाम स्थान संज्ञा जसः शी जसः स्थाने भवति। मया उक्तम् औ औट् अनयोः प्रत्यययोः स्थाने शी इति आदेशो भवति। न स्मर्यते? स्त्रीलिंगे स्त्रीलिंगे औ औट् औङ आपः रमा रमे रमाः रमा शब्दात् आवन्तात् परस्य औङः प्रथमादिवचनस्य औ प्रत्ययस्य द्वितीयादिवचनस्य औट् प्रत्ययस्य च स्थाने शी इति आदेशो भवति। तथैव नपुंसकलिंगे अपि भवति। केन सूत्रेण? नपुंसकलिंगे केन सूत्रेण भवति? स्त्रीलिंगे भवति औङ आपः इत्यनेन आवन्तात्। नपुंसकलिंगे तु आवन्तं नास्ति। तत्र केन सूत्रेण भवति? तत्रापि भवति औ औट् तयोः प्रत्ययोः स्थाने शी आदेशः। तत्र सूत्रं वर्तते नपुंसकाच्च। तस्मिन् शी इति प्रत्यये परतः नद्यां युस्त्र्याख्यौ नदी इति नदी संज्ञा भवति। ङीप् ङीस् ङीन् इत्यत्र यः अवशिष्यते ईकारः स्त्रीबोधकः स नदी संज्ञकः वर्तते। तस्मिन् प्रत्यये परतः अपि किं भवति? आच्छी नद्योर्नुम् इत्यनेन अवर्णान्तात् अंगात् परः यः शतुरवयवः तदन्तस्य नुमागमो भवति शी नद्योः परतः विकल्पेन। आच्छी नद्योर्नुम् इत्यनेन विकल्पेन नुमागमो भवति। तेन रूपद्वयं सिद्ध्यति। सीदन्ति सीदति नुमिसति सीदन्ति इति रूपं नपुंसकलिंगे प्रथमाद्विवचने अथवा स्त्री प्रत्यये नीपि क्षत्रि इति प्रत्ययः उगित वर्तते। ऋकारः उक् अस्ति तस्य इत संज्ञा अस्ति क्षत्रि प्रत्यये। अतः क्षत्रि प्रत्ययः उगित क्षत्रि प्रत्ययान्तं रूपम् उगिदन्तं तस्मात् उगितश्च इति स्त्रीत्व विवक्षायां ङीप् भवति। ङीपि परे अपि अथवा नपुंसकलिंगे औङः स्थाने स्यादेशे तत्रापि परतः नुमागमः विकल्पेन भवति। केन? आच्छी नद्योर्नुम् इति सूत्रेण। नुम् पक्षे रूपं भवति तुदन्ति। नुमागमः भावे भवति तुदति एवं सीदन्ति सीदति इति रूपद्वयं कदा भवति? यदा अयं धातुः तुदादौ पठ्यते तदा भवति। तर्हि प्रश्नः भविष्यति तर्हि तुदादौ एव पठ्यताम्। द्वादौ रूपद्वयं न सिद्ध्यति। किमर्थं न सिद्ध्यति रूपद्वयं?
भ्वादौ विकरणः शप अस्ति तत्र आच्छी नद्योर्नुम् इति विकल्पेन प्राप्तं नुमं बाधित्वा शप स्यनोर नित्यम इत्यनेन नित्यम नुमागमो भवति। यदि भ्वादौ एव सदधातोः पाठः स्यात् तर्हि शप शनोर नित्यम इत्यनेन नित्ये नुमागमे कृते सीदन्ति इति एकमेव रूपं स्यात्, सीदति इति न स्यात्। तत्सिद्ध्यर्थं तुदादौ अपि पाठः कृतः। तर्हि प्रश्नः, तर्हि तुदादौ एव पाठः क्रियताम्, भ्वादौ पाठस्य का आवश्यकता? रूपद्वयं तु तुदादौ पाठेन सिद्धम्। अस्यापि प्रश्नस्य समाधानं कर्तव्यम्। किं समाधानं? समाधानद्वयम्। भ्वादौ सदधातुः ज्वलाद्यन्तरगणः अस्ति। भ्वाद्यन्तरगणः अस्ति ज्वलादिगणः, तदन्तर्गतः अस्ति अयं सदधातुः शाद्ले विशरणगत्यवसादिनेषु इति। तेन किं भवति? ज्वलिति कसन्तेभ्यो णः इति सूत्रेण ज्वलादिभ्यः धातुभ्यः कर्तरि अर्थे णः प्रत्ययो भवति। तेन सीदति इति सादः इति रूपं सिद्ध्यति। यदि भ्वादौ ज्वलाद्यन्तर्गतः अस्य पाठः न स्यात् तदा कर्तरि अर्थे सः णः प्रत्ययः न स्यात्। तदर्थं णः प्रत्ययार्थं भ्वादौ अपि अस्य पाठः कृतः। किंच इदम् एकम् उत्तरं। द्वितीयम् उत्तरं, शप प्रत्ययः भवति भ्वादौ, सः पित् वर्तते। शपः पकारस्य संज्ञा अस्ति, शप प्रत्ययः पित् वर्तते। पितः ये भवन्ति ते अनुदात्ताः भवन्ति। अनुदात्तौ सुप्पितौ इति सूत्रेण पितः अनुदात्तत्व विधानं वर्तते। शप पित्वात् अनुदात्तो भवति। शस्तु पित् नास्ति, अतः सः अनुदात्तो न भवति, अपितु प्रत्यय स्वरेण उदात्तो भवति। प्रत्ययः आद्युदात्तश्च इति सूत्रेण शः आद्युदात्तो भवति। एवं च स्वरभेदः अस्ति। यदि बहुवादिकः अस्ति तर्हि तस्य मध्यमः अकारः सीदति इत्यत्र दकारोत्तरवर्ती अकारः अनुदात्तो भवति। यदि तौदादिकः अस्ति तर्हि उदात्तो भवति। इति स्वरभेदार्थः अपि उभयत्र अस्य धातोः पाठः कृतः वर्तते। भवतु अस्य सदधातोः ये प्रयोगाः सन्ति, सीदति इत्यादयः, तत्र सकारस्य उपसर्गस्थात् निमित्तात् इणः परस्य षत्वं भवति। यथा निषीदति, विषीदति, अधिषीदति, अनुषीदति। किंतु प्रति इति उपसर्गात् परस्य न भवति, अप्रत्ययः इति निषेधात्। अतः प्रतिसीदति अत्र षत्वं नास्ति। सधातु बहुवादिको वा स्यात् तौदादिको वा स्यात्, उभयोः अपि ग्रहणं वर्तते। प्रति भिन्नात् इण घटितात् उपसर्गात् परस्य सदः सकारस्य षत्वं भवति। निषण्णः, विषण्णः, अधिषण्णः प्रसिद्धाः शब्दाः सन्ति निषण्णादयः। एकः श्लोकः स्मर्यते रघुवंशस्य, तत्र सत्वस्य उदाहरणम् आगमिष्यति। स्थितः स्थितामुच्चलितः प्रयातां निषेदुषीमासनबन्धधीरः जलाभिलाषी जलमाददानां छायेव तां
भूपतिरन्वगच्छत् भूपति दिलीपः ताम नंदिनीं छाया इव अनुजगाम यदा नंदिनी स्थिता भवति तदा दिलीपः स्थितः भवति यदा नंदिनी चलति तदा दिलीपः अपि चलति यदा नंदिनी निषीदति तदा दिलीपः अपि निषीदति यदा सा जलं पिबति तदा अयमपि जलं पिबति तदैव पिबति अन्यथा न यदा सा जलं पिबति तदैव राजापि जलं पिबति एवं कथम अनुजगाम यथा छाया अनुगच्छति यत्र यत्र भवान् गच्छति तत्र तत्र छायापि गच्छति छाये उपमा कालिदासस्य कीदृशी उपमा वर्तते अनुगमनस्य छाया इव अनुगमनं कृतवान् राजा दिलीपः तत्र निषेदुषीम् इति प्रयोगः वर्तते नि इति उपसर्गः तस्मात् परः सेदुषी कुत्रत्यम् इदं रूपं ज्ञातुं शक्नुवन्ति सदधातोः लिटि लकारे लिटः स्थाने क्वसु इति आदेशे कृते छन्दसि लिट् लिटः कानज्वा क्वसुश्च इति सूत्रेण लिटः स्थाने क्वसुः आदेशो भवति यद्यपि छन्दसि भवति तथापि महाकविना लोकेपि तादृश रूपं प्रयुक्तं वर्तते तो लिट् लकारः अस्ति अतः धातोः द्वित्वं भवति लिटि धातोरनभ्यासस्य सद् धातोर्द्वित्वे कृते सद् सद् पूर्वस्य अभ्यास संज्ञायां हलादिशेषे ससद् एत्वाभ्यास लोपे सेद् प्रत्यये वस् इति अवतिष्ठते सेद् वस् सेद् वस् सेद् वस् इत्यस्मात् स्त्रीत्व विवक्षायां नीपि उगितश्च इत्यनेन तस्मिन् प्रत्यये वसोः संप्रसारणं वसः संप्रसारणे जाते वकारस्य उकारे संप्रसारणाच्च इति पूर्वरूपे सेदुस् इति रूपं जायते सेदुष अग्रे इ नीपः इकारः सेदुषी नि इति उपसर्गः नि सेदुषी अत्र नि इति उपसर्गात् इन घटितात् परस्य सेदुषी इत्यत्र यः सदधातोः सकारः तस्य सकारस्य मूर्धन्यादेशो भवति निषेदुषी अग्रे यः षी इत्यत्र मूर्धन्यः सकारः तस्य तु षत्वं भवति आदेश प्रत्ययो इत्यनेन यत्र उकारः इण् तस्मात् परः वस् इति प्रत्ययस्य अवयवः सकारः प्रत्ययावयवत्वात् तस्य षत्वं भवति तो निषेदुषीम् इति उदाहरणं वर्तते अन्यत् अपि उदाहरणं प्रसिद्धं वदामि नालम्बते दैष्टिकतां न निषीदति पौरुषे शब्दार्थौ सत् कविरिव द्वयं विद्वान् अपेक्षते न निषीदति पौरुषे निषीदति इति प्रयोगः तत्र नि इति उपसर्गात् परस्य सदेह सकारस्य मूर्धन्यादेशः अस्ति श्रीमद् भगवद गीतायां तम तथा कृपयाविष्ट मश्रुपूर्णाकुलेक्षणं विषीदन्तमिदं वाक्य मुवाच मधुसूदनः विषीदन्तं सद्धातोः लटि लटः स्थाने शत्रादेशे सीदत् इति प्रयोगः वि इति उपसर्गः विसीदत् वि इति उपसर्गात् परस्य सदः सकारस्य मूर्धन्यादेशः विषीदत् तस्मात् द्वितीय एकवचने विषीदन्तम् इति प्रयोगः भवतु अद्य अत्रैव पाठविरामः कर्तव्यः अग्रे स्तन्भेः इति सूत्रात् आरभ्य श्वः व्याख्यास्यते ओम शान्ति शान्ति शान्तिः।